श्रीगुरुभ्यो नमः। श्रीगणेशभुजङ्गस्तुतिः। श्रियः कार्यसिद्धेर्धियः सत्सुखर्धेः पतिं सज्जनानां गतिं देवतानां नियन्तारमन्तः स्वयं भासमानं भजे विघ्नराजं भवानीतनूजं। गणानामधीशं गुणानां सदीशं करीन्द्राननं कृत्तकन्दर्पमानं चतुर्बाहुयुक्तं चिदानन्दसक्तं भजे विघ्नराजं भवानीतनूजं। जगत्प्राणवीर्यं जनत्राणशौर्यं सुराभीष्टकार्यं सदा क्षोभ्यधैर्यं गुणिश्लाघ्यचर्यं गणाधीशवर्यं भजे विघ्नराजं भवानीतनूजं। चलद्वक्त्रतुण्डं चतुर्बाहुदण्डं मदस्राविगण्डं मिलश्चन्द्रखण्डं कनद्दन्तकाण्डं मुनित्राणशौण्डं भजे विघ्नराजं भवानीतनूजं। निरस्तान्तरायं परिध्वस्तमायं चिदानन्दकायं सदा मत्सहायम् अजस्रानपायं त्वजं चाप्रमेयं भजे विघ्नराजं भवानीतनूजं। वरं चाभयं पाशपुस्ताक्षसूत्रं सृणिं बीजपूरं करैः पङ्कजं च दधानं सरोजासनं शक्तियुक्तं भजे विघ्नराजं भवानीतनूजं। महामूषकारूढमाधारशक्त्या समाराधितां घ्रिं महामातृकाभिः समावृत्य संसेवितं देवताभिः भजे विघ्नराजं भवानीतनूजं। श्रुतीनां शिरोभिः स्तुतं सर्वशक्तं पतिं सिद्धिबुद्ध्योर्गतिं भूसुराणां सुराणां वरिष्ठं गणानामधीशं भजे विघ्नराजं भवानीतनूजं। गणाधीशसाम्राज्यसिंहासनस्थं समाराध्यमब्जासनाद्यैः समस्तैः फणाभृत्समाबद्धतुण्डं प्रसन्नं भजे विघ्नराजं भवानीतनूजं। लसन्नागकेयूरमञ्जीरहारं भुजङ्गाधिराजस्फुरत्कर्णपूरं कनद्भूतिरुद्राक्षरत्नादिभूषं भजे विघ्नराजं भवानीतनूजं। स्फुरद्व्याघ्रचर्मोत्तरीयोपधानं तुरीयाद्वयात्मानुसन्धानधुर्यं तपोयोगिवर्यं कृपोदारचर्यं भजे विघ्नराजं भवानीतनूजं। निजज्योतिषाद्योतयन्तं समस्तं दिवि ज्योतिषां मण्डलचात्मना च भजद्भक्तसौभाग्यसिद्ध्यर्थबीजं भजे विघ्नराजं भवानीतनूजं। सदा वासकल्याणपुर्यां निवासं गुरोराज्ञया कुर्वता भूसुरेण महायोगिवेल्नाडु सिद्धान्तिनाय कृतं स्तोत्रमिष्टार्धदं तत्पठध्वम् इति श्रीसुब्रह्मण्ययोगिकृत श्रीगणेशभुजङ्गस्तुतिः सम्पूर्णं शुभम्।